यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हि गौरी शङ्करार्धाङ्गी
यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी
यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी
यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी
यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ते कान्तां सुदुर्लभा।